ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु शैशिकप्रकरणं पठन्तः स्मः। शैशिकप्रकरणस्यास्य अस्माकं क्रमे तत्र 28 पाठः गतपाठः प्रवृत्तः। तस्मिन् 28 पाठे तत्र वयं सर्वादौ सूत्रं पठितवन्तः। विद्यायोनिसम्बन्धेभ्यो वुञ् इति। तत्र विद्यासम्बन्धवाचकः शब्दः योनिसम्बन्धवाचकः च यः शब्दः भवति तस्मात् तत्र वुञ् इति प्रत्ययः भवति ततः आगतः इत्यस्मिन् अर्थे। ततः आगतः इति प्रधानम् अर्थम् अधुना वयं पठन्तः स्मः। तर्हि उपाध्यायादागतः औपाध्यायकः, पितामहादागतः पैतामहकः इति रूपद्वयम् अस्माभिः साधितं। ततः ऋदन्तेभ्यः शब्देभ्यः तु ठञ् प्रत्ययस्य विधानं तत्र कर्तव्यमिति कृत्वा ऋतष्ठञ् इति सूत्रं तत्र अस्माभिः पठितम्। वुञः अयम् अपवादो भवति इत्यपि तत्र पठितं। तत्र हौत्रिकं भ्रातृकम् इति रूपद्वयम् अस्माभिः साधितं। हौतुः सकाशादागतं हौतृकं, भ्रातुः सकाशादागतं भ्रातृकम् इति रूपद्वयं तत्र अस्माभिः पठितं। ततश्च सूत्रान्तरम् अग्रिमं सूत्रं पठितं। पितुर्यच्च इतः प्राक्तनं ऋतष्ठिञ्, ततः परं पितुर्यच्च इति। नाम पितृ इति शब्दात् यत् इति प्रत्ययः भवति ततः आगतः इत्यस्मिन् अर्थे पक्षे नाम प्रकृतसूत्रे चकारग्रहणेन ठञः अपि विधानम् उच्यते। ठञ् अपि अत्र भवति इति। ततः तत्र यति नाम यत् प्रत्यये पक्षे पित्र्यम् इति रूपं भवति। ऋङ्कृतः यस्य इत्यादि सूत्राणाम् इत्यादि सूत्रद्वयस्य प्रवृत्त्या पित्र्यम् इति रूपद्वयं पित्र्यम् इति रूपं भवति। ठञः पक्षे तु पैतृकम् इति अन्यद् रूपमपि अत्र भवति। ततः परं सूत्रम् अस्माभिः पठितं गोत्रादङ्कवत् इति। तत्र गोत्र प्रत्ययान्तात् अङ्कवत् अर्थात् तस्येदम् इत्यत्र ये तत्र यः प्रत्ययः वुञ् अथवा अण् इत्यादयः ये प्रत्ययाः तत्र उक्ताः वर्तन्ते ते प्रत्ययाः अत्रापि भवन्ति। सङ्घाङ्कलक्षणे शून्यामण् तत्र तेन यः अण् इति उक्तः पुनः तत्रैव यः नाम अन्यः अपि गोत्रचरणाद् वुञ् इति वुञ् प्रत्ययः उक्तः सः तत्प्रकरणे यथा उक्तः तद्वत् अत्रापि भवति। ताभिः प्रकृतिभिः अत्रापि सः प्रत्ययः ततः आगतः इत्यस्मिन् अर्थे भवति। तत्र अङ्कशब्दस्य विशिष्टः कश्चन अर्थः अपि अस्माभिः अत्र दृष्टः। ततः तत्र अग्रिमं सूत्रम् अस्माभिः पठितं नयःशुचीश्वरक्षेत्रज्ञकुशलनिपुणानाम् इति। तत्र तस्य अर्थः दृष्टः। नाम एतद् उत्तरपदवृद्धिविधायकं पूर्वपदस्य तु पूर्वपदादेः तु विकल्पेन वृद्धिविधायकमिदं सूत्रम् अस्माभिः पठितं। तत्र नयः परेषां शुच्यादिपञ्चानाम् आदेः अचः वृद्धिः भवति। पूर्वपदस्य तु वा अर्थात् पूर्वपदस्य तु विकल्पेन वृद्धिः भवति। विदादौ परे नाम ञिदादौ परे नाम ञित्रणित् च यदा परतः भवति तदा तत्र क्रमशः अस्माभिः आशौचम् अशौचम् आनैश्वर्यम् अनैश्वर्यम् आक्षैत्रज्ञम् अक्षैत्रज्ञम् आकौशलम् अकौशलम् आनैपुणम् अनैपुणम् इत्यादीनि रूपाणि क्रमशः तत्र अस्माभिः पठितानि। समीचीनं। ततः परं सूत्रम् अस्माभिः पठितं हेतुमनुष्येभ्योऽन्यत्रस्यां रूप्यः इति। नाम हेतुवाचकात् शब्दात् मनुष्यवाचकात् च शब्दात् ततः आगतः इत्यस्मिन् अर्थे
तत्र रूप्य इति प्रत्ययः भवति। तत्र समादागतं समरूपं विषमादागतं विषमरूपम् इति हेतुवाचकात् शब्दात् रूप्यप्रत्ययस्य उदाहरणद्वयं दृष्टम्। एवमेव अन्यतरस्याम् इत्युक्तम्, अर्थात् विकल्पेन भवति। अतः पक्षे तत्र गहादित्वात् छप्रत्ययः भवति। समीयं विषमीयम् इति रूपद्वयमपि सिद्धं भवति इत्युक्तम्। ततः परं मनुष्यवाचकात् शब्दात् तत आगतः इत्यस्मिन् अर्थे रूप्य इति प्रत्ययस्य उदाहरणत्रयम् अस्माभिः दृष्टं। देवदत्तरूप्यं, दैवदत्तं, देवदत्तीयम् इत्येवं रीत्या। सम्यक्। गतपाठस्य अन्ते व्याख्यायाः च पङ्क्तिः इत्थम् आसीत्। हेतुभ्य उदाहरति, समादागतमिति मनुष्यवाचिन उदाहरति, देवदत्तरूप्यमिति एवं रीत्या इति एतावान् विशेषः अस्माभिः गते पाठे पठितः। एवञ्च तद्धितेषु शैषिकप्रकरणस्यास्य अयं पाठः तत्र 28 पाठः प्रवृत्तः। 29 पाठः अथवा 29 पाठः अधुना तत्र भवति आरब्धः। अतः इदानीम् अस्माभिः अग्रिमं सूत्रम् अत्र वर्तते पठनीयम्। तत्र अग्रिमं सूत्रं भवति एवं मयट् च। मयट् इति प्रथमान्तं पदं भवति, नाम प्रथमाविभक्तेः एकवचनान्तं पदं भवति। च इति तु तत्र अव्ययपदं भवति। समीचीनं। ततः तत्र किं किम् अनुवर्तते तद्द्रष्टव्यं। तत आगतः इति अनुवर्तते। समीचीनं। ततश्च प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा शेषे एते सर्वेपि अधिकाराः अत्र लभ्यन्ते। समीचीनं। ततः अस्य सूत्रस्य अर्थः अस्माभिः कर्तव्यः वर्तते। व्याख्याता किं कथयति तत् पश्यामः। उक्तविषये इति शेषः, नाम उक्तः विषयः कः विषयः? हेतुमनुष्येभ्यः अन्यतरस्याम् इति तु प्रायः न स्यात्, हेतुमनुष्येभ्यः इति स्यात्। उदाहरणानि दृष्ट्वा ज्ञास्यते। नाम हेतुवाचकात् शब्दात् मनुष्यवाचकात् च शब्दात् पञ्चम्यन्तात् तत आगतः इत्यस्मिन् अर्थे मयट् इति प्रत्ययः भवति इति। तत्र उदाहरणानि मूले द्रष्टव्यानि। सममयं कोऽर्थः? कथं विग्रहः? समादागतं सममयं। तर्हि सम इत्यस्मात् शब्दात् मयटः मय इति अवशिष्यते। एवं खलु। अतः सममय सुप्रत्ययः अं पूर्वरूपादिकं विधाय सममयम् इति रूपं सिद्धं भवति। एवमेव विषमवयं, विषमादागतं विषममयम् इति तत्र रूपं भवति। एवं मनुष्यवाचकात् तत्र उदाह्रियते मयटि सति देवदत्तमयं। देवदत्तशब्दात् मयट प्रत्ययः भवति, तस्य मय इति अवशिष्यते। देवदत्तमयम् इति रूपं सिद्धं भवति। एवमेव अन्यमनुष्यवाचकात् शब्दात् अपि मयट् प्रत्ययः तत आगत इत्यस्मिन् अर्थे कर्तुं शक्यते। यः आगतः सः पुंसीयति तर्हि देवदत्तमयः इति वक्तुं शक्यते। यदि देवदत्तात् काचिद् आगता तर्हि सा देवदत्तमयी टित्वात् ङी भविष्यति। अतः स्त्रीलिङ्गे अपि अत्र रूपम् अस्माभिः अवगन्तव्यं भवति। सम्यक्। इति एतत् सूत्रगतः कश्चन विशेषः भवति। ततः परम् अत्र सूत्रान्तरम् उच्यते। तच्च सूत्रम् इदं वर्तते। किम्? अग्रिमं सूत्रं प्रभवति इति। प्रभवति इत्यस्मिन् सूत्रे
एकमेव पदं वर्तते। इदञ्च पदं क्रियापदं भवति। समीचीनम्। अत्र प्र उपसर्गपूर्वक भूधातुः भवति। लट्लकारः प्रथमपुरुषः एकवचनं च भवति। समीचीनम्। अतः तत्र नाम प्रकृते किं किम् अनुवर्तते तद् द्रष्टव्यं। तत आगतः इत्येकम् अनुवर्तते सम्यक्। प्राग्दीव्यतोण् इति तत्र औत्सर्गिकः अण अपि आगच्छत्येव। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा एतत् सर्वमपि प्रकृते अनुवर्तते। समीचीनं। ततः सूत्रार्थः कर्तव्यः। व्याख्याता किं कथयति तत् पश्यामः। तत इत्येव आगत इति तु न वृत्तम्। ओह्, एवं वा? सत्यं सत्यं। तत आगतः इत्यस्मात् ततः एव अनुवर्तते। सत्यं सत्यम्। आगतः इति न अनुवर्तते। ततः प्रभवति इति तर्हि एकवाक्यता भविष्यति। नाम इत्यस्मिन् अर्थे पञ्चम्यन्तात् तदेव व्याख्यातारमपि पश्यन्तु। सः अपि कथयन्नस्ति प्रभवति इत्यर्थे। प्रभवति अर्थात् उद्भवति, निर्गच्छति। उदाहरणे इतोपि स्पष्टता भविष्यति। कथयति प्रभवति इत्यर्थे पञ्चम्यन्तात् नाम पञ्चम्यन्तं यत् पदं तस्मात् यथा विहितं प्रत्ययाः स्युः। नाम यथा विहितं प्रत्ययाः तत्र भवन्ति इति उच्यते। तर्हि उच्यते नाम प्रभवति कोऽर्थः? तत्र प्रभवशब्दस्य कोऽर्थः इति चेत् प्रथमप्रकाशः इति उच्यते। प्रथमप्रकाशः प्रभवः इत्युच्यते। प्रथमतया यस्य यस्मात् अथवा यत्र प्रथमतया यस्य प्रकाशः दर्शनम् अथवा उद्भावः भवति सः प्रभवः इत्युच्यते। प्रभवति इति प्रभवः उदाह्रियते। सम्यक् किम् उदाह्रियते? हिमवतः प्रभवति इति मूले पश्यन्तु। हिमवतः प्रभवति हैमवती गङ्गा इत्यस्ति खलु। तर्हि हिमवतः प्रभवति इति विग्रहः। तत्र व्याख्याता कथयति हिमवती प्रथमं प्रकाशते। एवं खलु। हिमवती प्रथमतया यस्याः प्रकाशो भवति, हिमवती प्रथमं प्रकाशते इत्यर्थः। भुवः प्रभवः इत्यपादानत्वं नाम हिमवतः प्रभवति इत्यत्र हिमवतः इत्यत्र हिमवतः अपादानसंज्ञा वर्तते। कारकप्रकरणे पठितं खलु अस्माभिः। भुवः प्रभवः अपादाने च पञ्चमी विभक्तिः भवति। अतः तया रीत्या अत्र पञ्चमी विभक्तिः अवगन्तव्या। क्व हिमवतः इत्यत्र। सम्यक्। ततः हिमवत् इति पञ्चम्यन्तात् प्रकृते ततः प्रभवति इत्यस्मिन् अर्थे औत्सर्गिकः अणप्रत्ययः भवति। हिमवत् अण। ततः आदिवृद्धिः हैमवत् अ मेलनेन हैमवता इति सिद्धं भवति। ततः स्त्रीलिङ्गे खलु अस्माभिः रूपं निर्मातव्यं वर्तते। मूले पश्यन्तु। हिमवतः प्रभवति हैमवती गङ्गा इति खलु उक्तं। तर्हि तत्र हिमवत् इति शब्दात् तत्र हिमवता इति हैमवत इति अण्णन्तात् शब्दात् टिड्ढाणयद्वयसजित्यनेन सूत्रेण ङिप्रत्ययः भवति। हैमवत इ तदनन्तरं तकारोत्तरवर्ती अकारः यः वर्तते तस्य अकारस्य लोपः भवति। हैमवत् इ हैमवती। सम्यक्। सुप्रत्ययः सस्य ऋत्वे हल्ङ्यादिना सोर्लोपे सति हैमवती इति रूपं सिद्धं भवति। एवं खलु। हिमवतः प्रभवति
हिमवतः प्रभवति हैमवती गङ्गा इत्युच्यते। गङ्गायाः विशेषणं हैमवती इति अस्ति। तर्हि हैमवती इत्यत्र तत्र ततः प्रभवति इति अर्थः अत्र वर्तते। पुल्लिङ्गे अपि भवितुमर्हति। हैमवतः यदि प्रथमतया प्रकाशः कस्यचित् हिमालये जायते अथवा ततः तस्य प्रभवः यदि जायते तर्हि सः पुमान् अपि भवितुमर्हति। नपुंसकलिङ्गस्थः शब्दः अपि भवितुमर्हति। परन्तु गङ्गायाः तु प्रसिद्धिरेव वर्तते, तस्याः प्रभवः हिमालयात् एव भवति इति कृत्वा हैमवती गङ्गा इति तत्र उच्यते। एवं खलु? ततः अस्मिन् सूत्रे तु एतावानेव तत्र विशेषः वर्तते। इदानीं वयम् अग्रिमं सूत्रं पश्यामः। अग्रिमं सूत्रं वर्तते विदूराञ्यः इति। सूत्रस्य आदौ पदच्छेदः तत्र द्रष्टव्यः। प्रकृते प्रथमं पदं भवति विदूरात् इति। द्वितीयं पदं भवति यः इति। विदूरात् इति पञ्चमी विभक्तेः एकवचनान्तं पदं भवति। यः इति प्रथमविभक्तेः एकवचनान्तं पदं भवति। सम्यक्। व्याख्याता कथयति ततः प्रभवतीत्येव। अर्थात् प्रकृतसूत्रं प्रति अपि तत आगतः इत्यस्मात् सूत्रात् ततः इत्यनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद् वा शेषे ये तत्सर्वमपि अत्र अनुवर्तते। गतसूत्रं प्रभवति इति अपि अत्र लभ्यते। सम्यक् अर्थः अर्थात् ततः प्रभवति इत्येव अत्र अपि वर्तते। सम्यक्। ततः अग्रे उदाह्रियते। अत्र कम् उदाहरणम् अत्र यच्छन्तः सन्ति तत् पश्यन्तु। वैदूर्यो मणिः इति। तत्र तर्हि विदूरात् आगतः, विदूरात् प्रभवति वैदूर्यः मणिः इत्युच्यते। तर्हि तत्र विदूर् इति शब्दात् प्रकृते ञ इति प्रत्ययः भवति। विदूर य। ञ इत्यस्य यः ञकारः सः इत्संज्ञकः, अतः आदिवृद्धिः भवति। वैदूर य यस्य चैतन्येन अकारलोपः भवति। वैदूर् य वैदूर्य सुप्रत्ययः सस्य ऋत्वविसर्गे सति वैदूर्यः इति रूपं तत्र सिद्धं भवति। कः अर्थः? विदूरात् आगतः वैदूर्यः। कः? मणिविशेषः। सम्यक्। तत्र विदूर् इति कश्चन स्थानविशेषः भवति भूमौ, यस्मात् मणीनां सम्प्राप्तिः भवति। तत् स्थानविशेषः विदूर् इत्युच्यते। तस्मादेव लब्धः अयं मणिः वैदूर्यः मणिः भवति इति तत्र उच्यते। सम्यक्। ततः परं तत्र सूत्रान्तरम् अस्मिन् सूत्रे नैव भाष्ये किमपि उक्तमस्ति। व्याख्याता कथयन्नस्ति, पश्यामः। कथयति विदूरशब्दः दन्त्यमध्यः बालवायाख्यदेशपर्यायः विदूरशब्दः इति भाष्ये स्पष्टं। बालवायः इत्युच्यते खलु। तर्हि बालवाय इति शब्दस्य अर्थः कः इति ममपि जिज्ञासा जायते एकवारम्। अतः तदर्थं कोशम् अहं दिदृक्षे। तत्र
बालवायजम् इति वर्तते। बालवाये वैदूर्यप्रभवे। ओह्, वैदूर्यम् इत्येव लिखितम् अस्ति। अस्तु, कदाचित् अत्र वाचस्पत्ये कश्चन विशेषः स्यात्, पश्यामः। बालवायज इत्येव वर्तते। अत्रापि अर्थविशेषो न दत्तः। तर्हि तदेव तत्र बालवायो नाम हिन्दीभाषायां वदन्ति खान, एवं वदन्ति खलु, ये तो कोयले की खान है अथवा मणियों की खान है, एवं रीत्या नाम संस्कृतेन अहं यदि बोधयितुं गच्छामि तर्हि एवं वक्तुं शक्नोमि। मणीनां कश्चन स्रोतो विशेषः, किञ्चन स्रोतः, यस्मात् तच्च भूमौ एव भवति। खननादिकं कृत्वा तत्र बृहत् परिमाणेन अन्वेषणं कृत्वा ततः मणीनां तत्र लाभः अथवा सम्प्राप्तिः भवति। समीचीनम्। अतः तत्र विदूरशब्दः प्रकृते एतादृशबालवायाख्यदेशपर्यायः वर्तते, नाम तादृशस्थानपर्यायः अत्र विदूरशब्दः वर्तते। विशेषेण दूरं विदूरम् इति तु अर्थः अत्र न ग्राह्यः इति भाष्ये स्पष्टं, नाम भाष्ये एव उक्तं वर्तते। अपि च किमुक्तं तत्र व्याख्यात्र दन्तमध्यः, नाम अयं विदूरशब्दः दन्त्यमध्यः वर्तते, नाम दकारः अस्य मध्ये वर्तते। कदाचित् थकारं वा धकारं वा अत्र भवन्तः न चिन्तयेयुः, अतः तत्र स्पष्टतया उक्तं वर्तते। समीचीनं। तर्हि ततः प्रभवति इत्यस्मिन् अर्थे विशेषेण विदूरान्यः इति इदं यत् सूत्रं, तस्य सूत्रस्य प्रयोजनं भवति, यच्च अस्माभिः अधुनैव दृष्टं। समीचीनं। ततः अनन्तरं तत्र सूत्रं पठ्यते। सूत्रं च भवति एवं, तद्गच्छति पथिदूतयोः इति। प्रकृतसूत्रस्य पदच्छेदः एकवारम् अस्माभिः कर्तव्यः। तत्र तद् इति प्रथमं पदं भवति। तत्र तत्पदं द्वितीयान्तं भवति, द्वितीयाविभक्तेः एकवचनान्तं भवति। तत्र द्वितीयान्तानुकरणं लुप्तपञ्चमीकम् इति भवति वस्तुतः। यतः तत्र तद् शब्दः वस्तुतः द्वितीयान्तस्य तत्र अनुकरणं कृतं वर्तते, परन्तु वस्तुतः पञ्चमी तत्र अस्ति, पञ्चम्याः लुक् भवति। वस्तुतः अर्थस्तु ततः द्वितीयायाः एव अपेक्षितः, नाम द्वितीयान्तमेव तत्, परन्तु पञ्चमी तत्र न श्रूयते, पञ्चम्याः लुक् कृतः वर्तते, नाम द्वितीया या वर्तते तस्याः अनुकरणमात्रमत्र विहितं वर्तते। द्वितीयान्तस्य तद् शब्दस्य प्रकृतिपद अनुकरणं भवति इति वा, अथवा तदेव नपुंसकलिङ्गे द्वितीयायाः विभक्तौ एकवचने यदि तद् इत्येव स्वीकुर्मः तर्हि तादृशः शब्दः अत्र लुप्तपञ्चमीकः एषः स्वीकृतः वर्तते, नाम तद् इत्येव वर्तते, परन्तु तस्मात् परतः वस्तुतः पञ्चमी विभक्तिः अस्ति, तस्याः च लुक् जातः वर्तते। अतः एव तत्र तस्मात् इति रूपं न श्रूयते, अपि तु तद् इत्येव श्रूयते इति तत्र कश्चन विशेषः उच्यते। समीचीनं। ततः तत्र अग्रे द्वितीयं पदं वयं पश्यन्तः स्मः, गच्छति। गच्छति इति क्रियापदं भवति। गम् धातोः लट्लकारे प्रथमपुरुषस्य एकवचने गच्छति इति रूपं तत्र भवति, एवं खलु। ततः पथिदूतयोः इति अग्रिमं पदं। कथं विग्रहः? पन्थाश्च दूतश्च, एवं खलु। पन्थाश्च दूतश्च अत्र इतरेतरयोगद्वन्द्वः भवति। पथिदूतौ तयोः, पथिदूतयोः इति। समीचीनं। सप्तमी विभक्तेः द्विवचनम् अत्र भवति, क्व पथिदूतयोः इति। एवञ्च प्रकृतसूत्रे तद् गच्छति पथिदूतयोः इति इमानि त्रीणि पदानि भवन्ति। सम्यक्। ततः
प्रकृतसूत्रं प्रति किं किम् अनुवर्तते तद् अस्ति अस्माभिः द्रष्टव्यम् इति चेत् किं कथयति व्याख्याता तदादौ पश्यामः किम् इति चेत् गच्छति इत्यर्थे द्वितीयान्तात् प्रत्ययाः स्युः। अत्र अनुवर्तनं कस्य कस्य तदेव प्रत्ययाः परश्च ज्ञाप्रातिपदिकाः तद्धिताः प्राग्दिव्यतोणसमर्थनां प्रथमाद् वा शेषे तत आगतः इत्यस्यापि अत्र अनुवर्तनं नास्ति। विशिष्टः कश्चन अर्थः प्रकृतसूत्रे उक्तः वर्तते। सम्यक् किमुक्तं तद्गच्छति पथिदूतयोः नैव व्याख्याता किं कथयति गच्छति इत्यर्थे द्वितीयान्तात् प्रत्ययाः स्युः नाम अस्मिन् अर्थे द्वितीयान्तात् शब्दात् प्रत्ययाः भवन्ति। सचेत गन्ता पन्थाः दूतो वा इत्यर्थे नाम सः गन्ता यदि कश्चन पन्थाः वर्तते अथवा दूतः वा वर्तते तर्हि भवन्तः चिन्तयेयुः भोः दूतः गच्छति अङ्गीकुर्मः सङ्गच्छते च परन्तु पन्थाः अपि गच्छति वा इति तत्र उच्यते नाम पन्थाः यः वर्तते तस्य गमनमपि सम्भवति वा इति चेत् तद् उदाहरणेषु भविष्यति स्पष्टता नाम पन्थाः इति अस्ति यदि तर्हि पथः अपि गमनं कथं सम्भवति तद् उदाहरणे स्पष्टीभविष्यति। उदाह्रियते किम् उदाह्रियते पश्यन्तु सृघ्नं गच्छति स्रौघ्नः पन्थाः दूतः वा इति एवं खलु सृघ्नं गच्छति इति विग्रहः तद्गच्छति पथिदूतयोः इति सूत्रं तु कृतमेव अस्ति अत्र एतदर्थमेव तर्हि सृघ्नं गच्छति सृघ्नं गच्छति पन्थाः तद्गच्छति सृघ्नं गच्छति पन्थाः दूतः वा इत्यस्मिन् अर्थे सृघ्न इति शब्दात् कः प्रत्ययः अम् प्रत्ययः कुतः यतः द्वितीयान्तात् इत्युक्तं वा न वा नाम द्वितीयान्तात् शब्दात् द्वितीयान्तात् तत्र द्वितीयान्तात् शब्दादेव तत्र पथ्यर्थे गम्यमाने दूतार्थे च गम्यमाने तत्र अयं प्रत्ययः नाम प्रत्ययः कः यथा विहितं प्रत्ययः एव खलु भवति नाम अण् इति प्रत्ययः एव खलु तत्र क्रियते अतः एव उदाहरणे पश्यन्तु सृघ्नं गच्छति स्रौघ्नः पन्थाः दूतः वा रूपं किं साधनीयं रूपं तु वर्तते स्रौघ्नः इति अतः तदेव सृघ्न इति शब्दात् तत्र अण् इति प्रत्ययः भवति अणः णित्वात् आदिवृत्तिः स्रौघ्न पुनः नकारोत्तरवर्तिनः वर्तीयः अकारः वर्तते तस्य अकारस्य लोपः भवति स्रौघ्न मेलनेन स्रौघ्न सुप्रत्ययः सस्यरुत्तविसर्गे सति स्रौघ्नः इति रूपं तत्र सिद्धं भवति समीचीनं ततः तत्र दूतः अपि भवति पन्थः अपि भवति तर्हि सृघ्नं प्रति गच्छति मार्गः पन्थः कथं गच्छति अर्थात् पन्थः तु तत्रैव स्थिरः भवति खलु तर्हि तत्र लक्षणया उच्यते तद् अयं पन्थः यः वर्तते अयं मार्गः यः वर्तते सः सृघ्नं प्रति गच्छति नाम अस्मान् सृघ्नाख्यं देशं मेलयति यदि अनेन एव पथा वयं गमिष्यामः तर्हि अयं मार्गः अस्मिन् पथि एव चलन्तः वयं तत्र सृघ्नदेशस्य सम्प्राप्तिं कर्तुं शक्नुमः इति अतः एवं सङ्गतिः तत्र बोधनीया एवमेव सृघ्नं गच्छति अयं दूतः इति कृत्वा अयं दूतः स्रौघ्नः दूतः वर्तते इति उदाहरणेषु तत्र विशेषः कश्चन द्रष्टव्यः समीचीनम् एतावान् विशेषः अस्मिन् सूत्रे वर्तते तद्गच्छति पथिदूतयोः इति ततः परम् अग्रिमं सूत्रम् अत्र अस्माभिः वर्तते पठनीयं तच्च भवति
एवम्। आम्, तद्गच्छति पथि दूतयोः इति पठितं खलु? आम्, अग्रे अस्ति अभिनिष्क्रामति द्वारम् इत्यस्ति। प्रकृतसूत्रे अभिनिष्क्रामति इति तत्र क्रियापदं भवति। अभि निर इति उपसर्गद्वयपूर्वकं क्रमु इति धातोः इदं क्रियापदं भवति। अभिनिष्क्रामति इति लट्लकारः प्रथमपुरुषः एकवचनं च। सम्यक्। द्वारम् इति तु प्रथमान्तं भवति, प्रथमविभक्तेः एकवचनं भवति। तत्र तद्गच्छति पथि दूतयोः इत्यस्मात् सूत्रात् तत् इत्यनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् इति सर्वमपि प्रकृते अनुवर्तते। तद्धिताः प्राग्दिव्यतोण समर्थानां प्रथमाद् वा शेषे इत्यादिकं सर्वं। किं कथयति व्याख्याता तत् पश्यामः, तद् द्रष्टव्यं। कथयति सः तु साक्षात् उदाहरणे प्रविष्टः, अतः सूत्रार्थः अस्माभिः स्वयं चिन्तनीयः। तत्र द्वितीयान्तात् प्रातिपदिकात् यथा तद् इति खलु अनुवर्तते। अभिनिष्क्रामति अर्थात् तत्र निर्गच्छति इत्यस्मिन् अर्थे अणप्रत्ययः भवति, परन्तु निर्गमनं यस्य भवति अथवा यस्मात् भवति तद्द्वारं भवेत् इत्यस्ति। उदाहरणे इतोपि विषयः स्फुटः भविष्यति। मूले उच्यते किं तद् इत्येव, नाम तद्गच्छति पथि दूतयोः इत्यस्मात् तद् इत्यनुवर्तते इत्यर्थः। तथा आगतः इति अर्थः तु इदानीं परिसमाप्तः, सम्पन्नः। अतः प्रकृते उदाह्रियते, उदाहरणम् अवलोक्यताम्। सृघ्नम् अभिनिष्क्रामति स्रौघ्नं कान्यकुब्जद्वारम् इति वर्तते। कः उदाहरणस्य अर्थः? नाम सृघ्नदेशं प्रति निर्गच्छति अथवा सृघ्नदेशं प्रति निर्गम्यते येन द्वारेण, तादृशः कान्यकुब्जदेशस्य द्वारविशेषः अथवा द्वारं स्रौघ्नम् इत्युच्यते। समीचीनम्। उदाहरणपठनेन वयं जानीमः किमुक्तं। सृघ्नम् अभिनिष्क्रामद्वारं स्रौघ्नं कान्यकुब्जद्वारं, नाम कान्यकुब्जदेशे तादृशम् एकं द्वारं निर्मितं वर्तते यस्मात् निर्गमनं यदि भवति तर्हि अग्रे सृघ्नदेशः लभ्यते अथवा सृघ्नदेशः प्राप्तः भवति यदि तस्मात् द्वारात् वयं निर्गच्छामः इति अभिप्रायः। अतः इदं द्वारं स्रौघ्नं द्वारं वर्तते कान्यकुब्जदेशे विद्यमानं। कान्यकुब्जद्वारमपि कीदृशम् इदं स्रौघ्नं कान्यकुब्जद्वारं वर्तते इत्यर्थः। समीचीनम्। इति कश्चन विशेषः एतत् सूत्रगतः भवति। व्याख्याता किं कथयति तत् पश्यामः। कान्येति अग्रे कथयति कान्यकुब्जाख्यजनपदस्य द्वारम् इत्यर्थः। तदेव तस्मिन् जनपदे एव सः तद्वारं भवति। अतः स्रौघ्नं कान्यकुब्जद्वारम् इत्युच्यते। नाम कान्यकुब्जस्य यद्वारं तस्य विशेषणम् इदं किं स्रौघ्नं। कुतः? यतः तत्र सृघ्नम् अभिनिष्क्रामति इदं द्वारम्, अतः इति कश्चन विशेषः अस्मिन् सूत्रे। अग्रिमं सूत्रं भवति किम्? इत्थम्। आम्, अधिकृत्य कृते ग्रन्थे इति पदच्छेदः द्रष्टव्यः। अधिकृत्य इति अव्ययपदं भवति।
पूर्वकात् कृ इति धातोः अथ अधि इति पूर्वपदं भवति। कृ इति धातोः क्त्वा प्रत्ययः क्त्वा स्थाने तत्र समासेन इं पूर्वेक्तो ल्यप् इत्यनेन सूत्रेण ल्यबादेशो भवति। अतः अधिकृ य ह्रस्वस्य प्रतिकृतुक् इत्यनेन तुगागमे सति अधिकृत् य अधिकृत्य इति रूपं भवति। विशेषेण एतादृशानां रूपाणां सिद्धिं वयम् अग्रे कृदन्तप्रकरणे करिष्यामः। समीचीनं। ततः प्रकृते सूत्रार्थः कर्तव्यः, परन्तु किं किम् अनुवर्तते तद् द्रष्टव्यं। तद् गच्छति प्रतिदूतयोः इत्यस्मात् तद् इत्यनुवर्तते। अतः एव मूले उक्तं किमुक्तं तद् इत्येव। सम्यक्। अभिनिष्क्रामद्वारम् इत्यत्रापि तथैव उक्तवान्। नाम तद् अर्थस्पष्टतायै नाम तद् इत्येव, नाम तद् इति अनुवर्तते एव इत्यर्थः। ततः प्रकृते अन्याः अनुवृत्तयः यथा पूर्वं प्रत्ययः परश्च ज्ञाप्रातिपदिकाः तद्धिताः प्राग्दीव्यतोणसमर्थानां प्रथमाद्वा शेषे इत्यादिकं पूर्वदेव अत्र अनुवर्तते। समीचीनं। कः अर्थः? व्याख्याता किमपि कथयति तदित्येव कथयति अधिकृत्य कृतः ग्रन्थः इत्यर्थे द्वितीयान्तात् प्रत्ययाः स्युः, नाम यथा विहितं प्रत्ययाः स्युः इति। अतः तद् अधिकृत्य कृतः ग्रन्थः इत्यस्मिन् अर्थे। एवं खलु, यथा आयुर्वेदम् अधिकृत्य ग्रन्थः वा, शरीरम् अधिकृत्य ग्रन्थः वा, मनः अधिकृत्य कृतः ग्रन्थः वा, एवं रीत्या तद् उदाहरणेषु स्फुटीभविष्यति। अयम् अर्थः उदाहरणेषु इतोपि अस्माकं स्पष्टः भविष्यति। समीचीनम्। अस्तु, तत्र उदाह्रियते मूले किं शारीरकम् अधिकृत्य कृतः ग्रन्थः शारीरकीयः इति। तत्र व्याख्याता कथयति शरीरस्यायं शारीरो जीवात्मा तमित्यर्थः। तस्येदम् इति अण्णन्तात् स्वार्थे कः, शारीरक इति शब्दः साध्यमानः वर्तते। तत्र शरीरशब्दात् आदौ तस्येदमित्यनेन तस्येदमित्यस्मिन् अर्थे अण् प्रत्ययः भवति औत्सर्गिकः। शरीर अण् आदिवृद्ध्यादिकं विधाय शारीर इति रूपं भवति। एवं खलु। ततः शारीर इत्यस्मात् स्वार्थे कप्रत्ययः अत्र विधीयते। शारीरक तदनन्तरं सु अं पूर्वरूपं नैव शारीरकः सत्यं शारीरकम् इति तु सिद्ध्यति, परन्तु ततः अग्रे खलु अस्माभिः तु रूपमत्र साधनीयं। शारीरकम् अधिकृत्य कृतः ग्रन्थः शारीरकीयः भवति। तर्हि शारीरक इत्यस्मात् शब्दात् छप्रत्ययः भवति, तस्य स्थाने इ आदेशः भवति। शारीरक ईय ककारोत्तरवर्धनः अकारस्य लोपः शारीरक ईय शारीरकीय सुप्रत्ययः सस्य रुत्विसर्गे सति शारीरकीयः इति रूपं सिद्धं भवति। एवं खलु। अतः अयं ग्रन्थः शारीरकीयः नाम शारीरकम् अधिकृत्य कृतः वर्तते। अयं ग्रन्थः नाम शरीरविज्ञानम् अस्मिन् ग्रन्थे वर्तते। शारीरकम् अस्मिन् ग्रन्थे वर्तते। शारीरकम् अधिकृत्य अयं ग्रन्थः विशिष्य निर्मितः वर्तते। अतः शारीरकीयः अयं ग्रन्थः। समीचीनम्। अत्र किमपि कथयति अग्रे, किं पश्यन्तु। व्याख्याता किमुक्तवान् इति आदौ पश्यामः। शरीरस्यायं शरीरो जीवात्मा तमित्यर्थः तस्येदम् इत्यण्णन्तात् स्वार्थकः इति तु दृष्टं पूर्वम्। अग्रे गते शारीरकीयवृद्धत्वाच्छः इति। एवं खलु, नाम तद् वृद्धाच्छः इत्यनेन प्रकृते शैशिकः छ इति प्रत्ययः भवति। एवं खलु, वृद्धसंज्ञा अस्ति खलु तस्य इति कृत्वा वृद्धाच्छः इत्यस्मात् छ प्रत्ययः सति शारीर
क इय अन्या रूपसिद्धिः अस्माभिः कृता एव शारीरकीयः इति रूपं सिद्धं भवति। समीचीनम्। अग्रे कथयति किम्? शारीरकं भाष्यम् इति त्वभेदोपचारात् इति। नाम तत्र अस्मिन् विषये किमेन उक्तं तत् परन्तु उपरि उच्यमानं वर्तते न समाधानं। नाम एवमपि प्रयोगः लभ्यते किं शारीरकं भाष्यम् इदं वर्तते। कथं तर्हि शारीरकम् अधिकृत्य कृतः ग्रन्थः तत्र शारीरकीयं भाष्यम् इति भवितुं नार्हति वा? यथा गतसूत्रम् अस्माभिः उदाहृतं तद्वद् अत्रापि रूपं स्यात् खलु। तर्हि कथं शारीरकं भाष्यम् इति श्रूयते? एवं खलु अत्रापि शारीरकीयं भाष्यमिति भवेत् खलु इति चेत् तस्य समाधानमुच्यते इति त्वभेदोपचारात्। नाम शरीरस्य इदं यत्किमपि वर्तते, शरीरस्य ज्ञानं वा शरीरस्य विज्ञानं वा यत्किमपि तदधिकृत्य ग्रन्थः अपि तत्र नाम शरीरस्य इदं यद्वर्तते किमपि शरीरसम्बन्धिज्ञानं तस्मिन् अपि च शरीरम् अधिकृत्य कृतः यः ग्रन्थः वर्तते तस्मिन् वा तत्र अभेदः उच्यते। अभेदेन तत्र लक्षणया अभेदः संस्थाप्यते, अभेदः प्रतिपाद्यते अथवा अभेदरूपिणा उपचारेण तथा क्रियते। उपचारो नाम लक्षणा इत्येव। नाम शारीरिकं यद् वर्तते ज्ञानम् अथवा विज्ञानं तत्प्रतिपादकग्रन्थोऽपि शारीरिकम् एव। कुतः? लक्षणया तत्र अभेदारोपः क्रियते। शारीरिकम् आदाय च यः ग्रन्थः तयोः मध्ये। अतः शारीरिकं भाष्यं नाम ग्रन्थः नाम अत्र भाष्यम् अस्ति ग्रन्थविशेषः। अतः अभेदेन तत्र अग्रे छप्रत्ययः न भवति। तस्मिन्नेव अभेदेन तत्र तत् शारीरिकम् अधिकृत्य ग्रन्थः अपि अथवा भाष्यमपि शारीरिकमेव भवति इति लक्षणया अभेदं संस्थाप्य उच्यते। सम्यक् इति तत्र विशिष्टस्य कस्यचित् प्रयोगस्य अत्र ग्रन्थकारः समर्थनं कुर्वन् अस्ति। नाम एतादृशाः अपि प्रयोगाः श्रूयन्ते बहवः, तेषामपि लक्षणया तत्र अभेदं संस्थाप्य साधुत्वं मन्तव्यं। शारीरिकम् अधिकृत्य भाष्यम् अथवा ग्रन्थविशेषः अथवा भाष्याख्यः ग्रन्थविशेषोऽपि शारीरिकः अथवा शारीरिकमेव तद् भाष्यं भवति इति एते प्रयोगाः साधनीयाः इति एतावान् विशेषः एतत् सूत्रगतः भवति। सम्यक्। ततः अत्र अग्रिमं सूत्रम् अस्माभिः पठनीयं वर्तते। अग्रिमं च सूत्रं वर्तते एवं किं शिशुक्रन्दयमसभद्वन्द्वेन्द्रजननादिभ्यश्चः इति अस्ति। पदपरिचयः आदौ ज्ञेयः। तत्र शिशुक्रन्दयमसभद्वन्द्वेन्द्रजननादिभ्यः इति पञ्चमी विभक्त्यन्तं पदं भवति। पञ्चमी विभक्तेः बहुवचनान्तम् इदं रूपं भवति। सम्यक्। ततः छः नाम छप्रत्ययो भवति। सः च छः प्रथमाविभक्तेः एकवचनान्तं पदं भवति अथवा तद् प्रथमाविभक्तेः एकवचनान्तं पदं भवति। सम्यक्। शिशुक्रन्दयमसभद्वन्द्वेन्द्रजननादिभ्यः इत्यस्य विग्रहं पश्यामः। तत्र शिशुक्रन्दश्च यमसभञ्च द्वन्द्वश्च इन्द्रजननादयश्च
शिशुक्रन्दयमसभद्वन्द्वेन्द्रजननादयः तेभ्यः शिशुक्रन्दयमसभद्वन्द्वेन्द्रजननादिभ्यः इति पञ्चम्यन्तं तत्र उक्तमेव खलु। अत्र येषु द्वन्द्वः उक्तः तेषु अपि समासान्तराणि सम्भवन्ति। यथा शिशुक्रन्द इति शब्दः खलु उक्तः प्रथमः शिशुक्रन्दः, शिशूनां क्रन्दः शिशुक्रन्दः, षष्ठी तत्पुरुषः भवति। यमसभम् इत्युक्तं खलु, यमस्य सभः यमसभम्। विभाषासेनासुराच्छायाशाला निशाना न, तत्तु शालाविषये अस्ति। अत्र नपुंसकत्वं द्रष्टव्यम्। अस्तु, नाम यमस्य सभः यमसभम् इति खलु उच्यते। प्रायः पूर्वं पठितमिति स्मरामि। अस्तु, भवतु नाम। ततः एतावदेव। अस्तु, भवतु नाम। सूत्रार्थः कर्तव्यः। किं किम् अत्र अनुवर्तते तत् पश्यामः। अधिकृत्य कृते ग्रन्थे इति समग्रमपि सूत्रमत्र अनुवर्तते। तद्गच्छति प्रतिदूतयोः इत्यस्मात् सूत्रात् तद् इत्यनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः प्राग्दीव्यतोणसमर्थानां प्रथमाद्वा शेषे ये ते सर्वेपि यथा यथम् अत्र अनुवर्तन्ते। समीचीनम्। ततः प्रकृते सूत्रार्थः कर्तव्यः। व्याख्याता किं कथित तत् पश्यन्तु। शिशुक्रन्द यमसभः द्वन्द्व इन्द्रजननादिः, एवं खलु। एवं खलु, इन्द्रजननादि एभ्यः छः स्यात् अधिकृत्य कृते ग्रन्थे इत्यर्थः इति। इत्यर्थे इति वक्तव्यमस्तु। नाम येभ्यः छप्रत्ययः विवक्षितः, नाम छप्रत्ययविधायकमपि इदमेव सूत्रं वर्तते। येभ्यः शब्देभ्यः छप्रत्ययः विवक्षितः ते शब्दाः अपि अत्र पठिताः वर्तन्ते, परन्तु अधिकृत्य कृते ग्रन्थे इत्यस्य गतसूत्रात् अत्र अनुवर्तनं कर्तव्यं भवति सूत्रस्य अर्थस्य सम्पूर्त्यर्थम्। तत्र अस्तु, अयं सूत्रार्थः उक्तः। इदानीम् अग्रे किम् उच्यमानमस्ति तत् पश्यामः। मूले तु तावत् साक्षात् उदाहरणानि उच्यमानानि सन्ति। शिशूनां क्रन्दनं शिशुक्रन्दः, सम्यक्। तमधिकृत्य कृतः ग्रन्थः शिशुक्रन्दीयः इति भवति। एवं खलु। अधिकृत्य कृते ग्रन्थे तद् गच्छति प्रदूतयो इत्यस्मात् तद् इति आगच्छति। तद् इत्यनेन प्रकृते किं शिशुक्रन्दम् अधिकृत्य तच्छब्देन शिशुक्रन्दः अत्र ग्राह्यः वा न वा। तर्हि शिशूनां क्रन्दनं शिशुक्रन्दः इत्युक्तं किल। तम् अधिकृत्य, नाम शिशुक्रन्दनम् अधिकृत्य कृतः यः ग्रन्थः सः शिशुक्रन्दीयः भवति। शिशुक्रन्द अम् द्वितीयान्तता वर्तते खलु अस्य। शिशुक्रन्द अम् इति द्वितीयान्तात् प्रकृते छप् प्रत्ययः, तस्य स्थाने ईय इति आदेशः। शिशुक्रन्द ईय। तदनन्तरं शिशुक्रन्द इत्यत्र यः अन्ते अकारः वर्तते तस्य अकारस्य लोपः भवति। शिशुक्रन्द ईय, शिशुक्रन्दीय। सुप्रत्ययः सस्य ऋत्विसर्गे सति शिशुक्रन्दीयः इति रूपं सिद्धं भवति। एवं खलु। ततः अग्रे कः शब्दः पठितः? यमसभः इति खलु। यमस्य सभः यमसभम् इत्युच्यते वा न वा। क्लीबत्वं निपातनात्। आमामामां, तदेव वदामि। पूर्वं तादृशं नपुंसकलिङ्गविधानं न पठितं। नैव कथयति, अस्ति अत्र विचारः अस्ति अग्रे। कथयति यमस्य सभः यमसभम्
एवं खलु नाम अस्मिन् सूत्रे एव यमसभः शब्दस्य निपातनात् यमसभशब्दस्य नपुंसकलिङ्गत्वम् अथवा निपातनादेव नपुंसकलिङ्गत्वं शब्दस्य ज्ञातव्यम् इति मूले एव उक्तं क्लीबत्वं निपातनात् तत्र व्याख्याता किञ्चित् विचारं प्रस्तौति किं कथयति पश्यामः निपातनात् कथयति सभः राजा इति तु नपुंसकत्वं न भवति सभः राजा मनुष्यपूर्वा इति सूत्रं पठितमस्ति पूर्वं सभः विषये नाम तेन तु प्रकृते नपुंसकत्वं न भवति कुतः कथयति तत्र अमनुष्यशब्दो रूढ्या रक्षःपिशाचादीन् आह इति इत्युक्तेरिति भावः इति सभः राजा मनुष्यपूर्व अमनुष्यपूर्व इति खलु उच्यते अमनुष्यशब्दः रूढ्या रक्षःपिशाचादीनाः इति नाम अमनुष्यशब्देन तत्र रक्षांसि अर्थात् राक्षसाः अपि च पिशाचाः एव तत्र गृह्णाति कः अमनुष्यशब्दः अतः मनुष्यशब्दानां विषये तु तन्न भवति यमसभः इत्यत्र तु यद्यपि यमः अमनुष्यवाचकः स्यात् नाम परन्तु राक्षसभिन्नः पिशाचभिन्नश्च वर्तते अतः तत्र अस्माभिः रूढ्या यः सिद्धान्तः प्रतिपादितः नाम अमनुष्यशब्दः रूढ्या रक्षःपिशाचादीनाः इति एषः विचारः तत्र कृतः वर्तते भवन्तः गत्वा पश्यन्ति इति क्व सभः राजा मनुष्यपूर्वा इत्यत्र अतः तत्र प्रकृते तेन सूत्रेण नपुंसकत्वं वक्तुं न शक्यते येन सभः राजा मनुष्यपूर्वा अतः प्रकृतिनिपातनादेव नपुंसकत्वं वक्तव्यम् इति अस्ति उच्यमानम् अतः यमसभम् इत्येव भवति उक्तं खलु यमस्य सभः यमसभम् यमशब्दस्य च अनेकः अर्थः वाङ्मये वर्तते कोशेषु च वर्तते तद्दृष्ट्वा यथा सङ्गति अथवा यथा प्रसङ्गम् एते व्यवहाराः कर्तव्याः कथयति यमसभीयः इति कथयति कथं विग्रहः इति चेत् यमसभम् अधिकृत्य कृतः ग्रन्थः एवं खलु यमसभम् अधिकृत्य कृतः ग्रन्थः इत्यस्मिन् अर्थे शिशुक्रन्द यमसभद्वन्द्वेन्द्रजननादिभ्यश्च इत्यनेन सूत्रेण छ प्रत्ययः यमसभः छकारस्य इ आदेशः यमसभु ईय यमसभीय सु अं पूर्वरूपादिकं विधाय यमसभीयम् इति रूपं सिद्धं भवति एवं खलु ततः अग्रे उदाह्रियते यमसभ एतदनन्तरं किमस्ति सूत्रे शिशुक्रन्द यमसभद्वन्द्व इति वर्तते द्वन्द्वस्य विषयः अग्रे वर्तते तस्य उदाहरणं दत्तमस्ति किरातार्जुनीयं तर्हि अत्रादौ द्वन्द्वः सम्पादनीयः भवति किरातश्च अर्जुनीयश्च किरातार्जुनीयौ एवं किल तौ अधिकृत्य कृतः ग्रन्थः किरातार्जुनीयम् इत्युच्यते एवमेव रावणार्जुनीयम् इत्यपि श्रूयते अथवा अर्जुनरावणीयम् इत्यपि कश्चन ग्रन्थः श्रूयते एवं खलु एवं तत्र अन्यः अपि प्रयोगः श्रूयते खलु यथा किरातार्जुनीयम् अर्जुन वाक्यपदीयं वाक्यं च पदं च वाक्यपदे अधिकृत्य कृतः ग्रन्थः वाक्यपदीयम् इति प्रसिद्धः ग्रन्थः व्याकरणस्य अस्ति अतः तत्रापि एवं विग्रहः कर्तुं शक्यते वा इति मया चिन्त्यते कुतः द्वन्द्वाच्छ प्रत्ययस्य इदम् उदाहरणं वर्तते अधिकृत्य कृते ग्रन्थे इत्यस्मिन् अर्थे समीचीनं ततः शिशुक्रन्दयमसभद्वन्द्वे इन्द्र अग्रे किमर्थम् इन्द्रजननादिभ्यश्च इन्द्रजननादि नाम इन्द्रजननादिगणः एव कश्चन वर्तते तस्मिन् गणे केचन शब्दाः सन्ति पठिताः
यथा इन्द्रजनन, प्रद्युम्नागमन, सीतान्वेषण, विरुद्धभोजन इत्यादयः केचन शब्दाः पठिताः वर्तन्ते। तर्हि तत्र उदाह्रियते, मूले किम् उदाहृतम्? इन्द्रजननादिः आकृतिगणः। नाम आकृतिगणोऽयं वर्तते, नाम एवं जातीयाः अन्येऽपि प्रयोगाः अस्मिन् गणे शक्याः अन्तर्भावयितुम् इति उच्यते। समीचीनं। तर्हि तत्र कथं विग्रहः? इन्द्रजननं, जननं नाम तस्य जन्म, इन्द्रजननम् अधिकृत्य कृतः ग्रन्थः खलु। कः भवति? इन्द्रजननीयम् इति खलु। शिशुक्रन्दयमसभद्वन्द्वेन्द्रजननादिभ्यश्च इत्यनेन सूत्रेण छ प्रत्ययः। अतः इन्द्रजननीय, इन्द्रजनन ईय, इन्द्रजननीय सु पूर्वरूपादिकं कृत्वा इन्द्रजननीयम् इति रूपं सिद्धं भवति। अग्रे एकम् इतोपि दत्तं, नाम इन्द्रजननादिगणे पठिता शब्दं, इन्द्रजननादिगणे पठितं शब्दमेव आदाय अग्रिममपि उदाहरणं प्रदत्तं। किं? पश्यन्तु। विरुद्धभोजनीयं। कथं विग्रहः? विरुद्धभोजनम् अधिकृत्य कृतः ग्रन्थः इत्यस्मिन् अर्थे विरुद्धभोजन इति द्वितीयान्तात् प्रातिपदिकात् एवं खलु। अधिकृत्य कृते ग्रन्थे इत्यस्मिन् सूत्रे छ प्रत्ययः, तस्य ईय आदेशः। तत्र विरुद्धभोजन भोजन ईय, विरुद्धभोजन ईय नकारोत्तरवर्तिनः अकारस्य लोपे सति विरुद्धभोजनीय सु पूर्वरूपादिकं कृत्वा विरुद्धभोजनीयम् इति तत्र भवति रूपं सिद्धम्। समीचीनम्। इति अस्मिन् सूत्रे वर्तते कश्चन विशेषः। अधुना वयम् अग्रिमं सूत्रं पठामः। अग्रिमं च सूत्रं वर्तते एवं। कथं? सोऽस्य निवासः, एषः अग्रिमः विशिष्टः अर्थः आरब्धः वर्तते। तत्र कथं पदच्छेदः? सः इति प्रथमान्तं पदं भवति। अस्य, सः इत्यत्र मूलशब्दः कः? तद् इति। तस्य प्रथमाविभक्तेः एकवचने पुल्लिङ्गे अयं प्रयोगः भवति, सः इति। इदम् इति शब्दस्य षष्ठीविभक्तेः एकवचने अस्य इति भवति। निवासः, निवासः इत्यत्र प्रथमाविभक्तिः एकवचनं च भवति। सम्यक्। प्रकृते प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः प्राग्दीव्यतोणसमर्थानां प्रथमाद्वा शेषे इति च अनुवर्तते। उदाह्रियते। किं? पश्यन्तु। सृघ्नः निवासः अस्य स्रौघ्नः इति। सृघ्नः नाम ग्रामविशेषः, देशविशेषः वा अथवा नगरविशेषः। सः अस्य निवासः वर्तते, नाम अयं तत्र निवसति। क्व? सृघ्ने निवसति। सृघ्नः अस्य निवासः। सः स्रौघ्नः, यस्य निवासः स्रौघ्नः भवति, सः यस्य निवासः सृघ्नः भवति, सः स्रौघ्नः भवति। समीचीनम्। अतः सृघ्नशब्दात् अत्र सोऽस्य निवासः इत्यनेन सूत्रेण औत्सर्गिकः अण भवति। सृघ्न अण। अन्यत् कार्यं वयं जानीमः। आदिवृद्धिः अलोपः स्रौघ्न अस्रौघ्न सुप्रत्ययः सस्य रुत्वविसर्गे सति स्रौघ्नः इति रूपं तत्र भवति सिद्धम्। सम्यक्। ततः अग्रे अत्र सूत्रं वर्तते। एतत् सूत्रं वयम् अग्रिमे पाठे एव पठिष्यामः, यतः अत्र केचन सन्ति विचाराः। व्याख्याता कथयति सोऽस्य निवासः इत्यत्र किं कथितं पश्यामः। अस्मिन् अर्थे प्रथमान्तप्रत्ययाः स्युः, प्रथमान्तात् प्रत्ययाः स्युः। कुतः प्रथमान्तात् इत्युक्तं? यतः सः इति प्रथमं पदं प्रथमान्तं वर्तते खलु, अतः। कथयति यत्र सम्प्रत्युष्यते सः निवासः इति भाष्यं। नाम यत्र सम्प्रति उष्यते, यत्र वयं सम्प्रति नाम अधुना यत्र निवासं कुर्वन्तः स्मः
सः निवासः भवति इत्युच्यते, भाष्ये कथ्यते। सम्यक्। इति कश्चन विशेषः एतत् सूत्रगतः वर्तते। अग्रिमं सूत्रमादाय वयम् अग्रिमे पाठे पठिष्यामः। अत्रैव तावत् मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तीः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अस्माकं क्रमे तद्धितेषु शैशिकप्रकरणस्यास्य तत्र 29 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।